वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालां प्रति सर्वेभ्यः स्वागतं याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य लघुशब्देन्दुशेखरे शब्दाधिकारे अजन्तभागे विश्वपाशब्दविचारमारभ्य शेषोघ्य सखि इति सूत्रपर्यन्तं पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति विश्वपाशब्दविचारः। विश्वं पातीति विश्वपः, विश्वपाशब्दः, विश्वं पाति आकारान्तः। अत्र विच्प्रत्ययो वा क्विप्रत्ययो वा इति विचारः। द्वितीयः अंशः दीर्घाद्यसि च दीर्घाद्यसि इति च परे पूर्वसवर्णदीर्घः न भवति। अत्र दीर्घाच्छसि इति न्यासः कर्तुं शक्यते किल इति विचारः। तृतीयः अंशः आतो धातोः। अनेन सूत्रेण आकारलोपः विहितः भसंज्ञायाम्। अत्र आतो अनापः इति न्यासः कर्तुं शक्यते किल इति विचारः। चतुर्थः अंशः आतोनापः आतो धातोः। अत्र आतः इति योगविभागं कृत्वा वार्तिकं प्रत्याख्यातवान् भाष्यकारः। अत्र धातुपदस्य आबन्तनिवृत्तिमात्रफलकत्वम् इति अर्थप्रतिपादनम्। पंचमः अंशः शेषोघ्यसखि। घिसंज्ञाविधायकम् एतत् सूत्रम्। अत्र शेषग्रहणस्य किं प्रयोजनम् इति विचारः। अन्तिमः अंशः आङ्गोनास्त्रियाम्। आङ् इति टा संज्ञा प्राचाम् एवं रीत्या विचारः प्रवर्तते। एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः विश्वं पाति विश्वपाः। अत्र विच् प्रत्ययः आतो मनिन् क्वनि क्वनिपश्च इति चकारात् अत्र विच् ततः अन्येभ्योऽपि दृश्यन्ते तेन विच् प्रत्ययः। यद्यपि विच् छन्दस्येव तथापि कीलालपः आगतम् इत्यादि भाष्यप्रयोगात् आदन्तेभ्यः क्वचित् विच् प्रत्ययः लोकेऽपि दृश्यते। ततः दीर्घाद्यसि च। अत्र दीर्घाच्छसि इति न्यासः भवतु। दीर्घाद्यसि च इति किमर्थं? लाघवात् चकारस्य आवश्यकता नास्ति इति विचारः। आतो धातोः अस्य सूत्रस्य स्थाने आतोनापः इति न्यासः कर्तुं शक्यते किल। आतोनापः इति वार्तिककृतः न्यासः। आतः अनापः एतत् भाष्यकारैः आतः इति योगविभागेन प्रत्याख्यातं वर्तते। अयं विचारः। अत्र धातुपदं फलैक्याय नाम प्रत्याख्यान आरम्भपक्षयोः फलैक्याय आबन्तनिवृत्तिफलकत्वम् अंगीकार्यं। धातुपदम् अत्र तात्पर्यग्राहकम् इति अंगीकार्यम्। आबन्तभिन्न अधात्ववयव आकारान्तानां लोपः अंगीक्रियते आतो धातोः इति सूत्रेण। अत्र किं प्रमाणम् इति प्रश्ने तत्र भाष्यं शेखरकारैः प्रमाणत्वेन प्रदर्शितम्। शेषोघ्यसखि शेषग्रहणस्य किं प्रयोजनम् इति विचारः। यु यु स्त्रियाख्यौ नदी यु इत्यनुवर्तते। यु इत्यस्य प्रयोजनं किं? यदि यु इति नास्ति मात्रे मातृ तत्रापि घिसंज्ञा प्रवर्तेत। अयं दोषः। ततः आङ्गोनास्त्रियाम्। आङ्गः अस्त्रियां ना इति आदेशः विधीयते। आङ् इति स्वादिषु नास्ति ता संज्ञा प्राचाम्। विश्वं पातीति विश्वपाः। अत्र आतोनुपसर्गे कः?
आदन्तः धातुः भवति कर्मणि उपपदे गोदायः गोदः गाः ददाति आदन्तः धातुः कप्रत्ययः आतो लोप इति च आकारलोपः एवञ्च तथा कप्रत्ययः यथा तत्र कृतः तद्वत् तत्र आकारान्तधातुत्वेन कप्रत्ययः प्राप्नोति वासरूपो स्त्रियाम् असरूपः अपवादप्रत्ययः उत्सर्गस्य वा बाधः अतः अन्येभ्योऽपि दृश्यन्ते आतो मनिन् क्वनिब्वनिपश्च चकारेण विचः संग्रहः अतः आते अन्येभ्योऽपि दृश्यन्ते इति सूत्रेण अत्र विच् प्रत्ययः यद्यपि विच् प्रत्ययः छान्दसः वैदिकप्रयोगे एव एतादृशः परन्तु विश्वप इति लौकिकप्रयोगः कथम् इति प्रश्नः जायते विभाषा पूर्वाह्न इति सूत्रे भाष्ये कीलालप आगतं षष्ठ्यन्तम् तत्र कीलालपः इति प्रयोगः कृतः लोके लौकिकः प्रयोगः यदि कप्रत्ययः तर्हि ह्रस्वान्तः भवेत् कीलालप इति शब्दः भवेत् तर्हि कीलालपस्य इति प्रयोक्तव्यं स्यात् अतः एतादृश भाष्य प्रयोग बलेन विच् प्रत्ययः लोकेऽपि दृश्यते कीलालपः क्विबन्त एव भवतु कुतः अत्र विच् प्रत्ययः छान्दसः विच् प्रत्ययः अत्र किमर्थम् अङ्गीकार्यः इति चेत् तथा मास्तु क्विपः आदन्तेभ्यः कर्तुं न शक्यते भाष्यानुक्त क्विभ्यः आदन्तेभ्यः अनभिधानम् अर्थात् आदन्तात् क्विपः अनभिधानमेव आदन्तेभ्यः क्विपः अनभिधानम् अङ्गीकृतं किल तत्र किं प्रमाणम् इति प्रश्नः भवति यौ स्त्र्याख्यौ नदी तत्र सूत्रे भाष्ये विच् प्रत्ययः उक्तः आकारान्तात् न तु क्विप्रत्ययः अत एव शंस्थाः इत्यादि प्रयोगेषु एत्वन्न कृतं घुमास्ता गापा जहाति सांहलि यदि क्विप्रत्ययः स्यात् तर्हि एत्वं कुर्यात् एवञ्च विश्वपा शब्दः विजन्तः परन्तु कैयटादयः क्विबन्तः इति अभिप्रयन्ति तर्हि तत्र शंस्थाः इत्यादौ यदि क्विप् तर्हि एत्वं प्रवर्तेत इत्युक्तौ एत्वं तैः अन्यथा प्रकारान्तरेण वारितं कथं वारितम् एत्वम् अवकारादौ इति अर्थात् वकारादिभिन्ने प्रत्यये परे एत्वम् इति वचनेन अत्र संस्थाः इत्यादिषु क्विप्यपि एत्वस्य प्रसक्तिः नास्ति एवं रीत्या कैयटादीनां मते विश्वपा शब्दः क्विबन्तः शेखरकारमते विजन्तः इति भेदः वर्तते दीर्घाद्यसि च दीर्घात् ज्यसि इचि च इचि च्यनुवर्तते दीर्घाद्यसि इचि च परे पूर्वसवर्णदीर्घः न भवति इति चकाराभावे दीर्घाद्यसि च इति यदि चकारः न स्यात् तर्हि एवं व्यवस्था स्यात् कथं वर्तते इदानीं दीर्घाद्यसि अर्थात् दीर्घात् ज्यसि इति ह्रस्वाकारात् इचि एवं व्यवस्था स्यात् एवं संभावना स्यात् अतः चकारः कृतः कृते चकारे इचि अपकृष्यते एवञ्च दीर्घात् ज्यसि इचि च परे पूर्वसवर्णदीर्घः न भवति अयमर्थः लभ्यते अत्र कश्चन आक्षेपः क्रियते भवतु दीर्घाद्यसि च इति किमर्थं शसि
पूर्वसवर्णदीर्घः अपेक्ष्यते। तर्हि प्रथमयोः पूर्वसवर्णः इति सूत्रं, तदनन्तरं दीर्घाच्छशि इति न्यासः भवतु। तदनन्तरं तस्माच्छशो नः पुंसि, अर्थात् तस्माच्छशः इति सूत्रात् प्राक् प्रथमयोः इति सूत्रादनन्तरं मध्ये एवं न्यासः भवतु। कथं? दीर्घाच्छसि, अर्थात् दीर्घात् शसि परे पूर्वसवर्णदीर्घः। प्रथमयोः पूर्वसवर्णः तेनैव सिद्ध्यति। तेनैव सिद्धौ सत्यां दीर्घात् शसि इति सूत्रं नियमाय कल्पते। कथं नियमः? दीर्घात् शस्येव इति। एवञ्च चकार अकरण प्रयुक्त लाघवं वर्तते। तस्मात् शशो नः पुंसि इति सूत्रे शसः ग्रहणस्य आवश्यकता अपि नास्ति, बहु लाघवं वर्तते। अतः दीर्घात् शसि एवमेव भवतु, दीर्घात् जसि च एवं गुरुभूतं किमर्थम् इति प्रश्नः। समाधानमुच्यते, दीर्घात् शसि इति न्यासः कर्तुं न शक्यते। कुतः? भवता किमुक्तं? पूर्वसूत्रेण सिद्धे इदं सूत्रं नियमाय भवति इत्युक्तं। कथं नियमः? दीर्घात् यदि पूर्वसवर्णदीर्घः तर्हि शस्येव इति। परन्तु एवमपि नियमः कर्तुं शक्यते। शसि यदि पूर्वसवर्णदीर्घः तर्हि दीर्घादेव। विपरीतनियमोऽपि कर्तुं शक्यते। राजाज्ञा वा एवमेव कर्तव्यमिति विनिगमना नास्ति। तर्हि शशि यदि पूर्वसवर्णदीर्घः तर्हि दीर्घादेव इति नियमः क्रियते। तर्हि ह्रस्वान्तात् शशि परे पूर्वसवर्णदीर्घः न भवेत्। तर्हि रामान् इति रूपं न सिद्ध्येत्। रामा शस्, रामा अस्, पूर्वसवर्णदीर्घः न भवति। पररूपम् अतो गुणे रामस्, इदानीं नत्वे रामन् इति अनिष्टं स्यात्। अतः दीर्घाच्छसि इति न्यासः न युक्तः। आतो धातोः इति विश्वपा शब्दविषये इदं सूत्रं प्रस्तुतम्। आकारान्तः यः धातुः तदन्तस्य भस्याङ्गस्य लोपः अनेन सूत्रेण विधीयते। विश्वपा शब्दात् शस् प्रत्ययः यचिभं यादिषु अजादिषु कप्रत्ययावदिषु स्वादिषु असर्वनामस्थानेषु परेषु। अतः विश्वपा शब्दात् शस् प्रत्ययः। शस् प्रत्यये भसंज्ञायाम् आकारलोपे विश्वपः इति रूपम्। जस् प्रत्यये रूपं कथं भवति? विश्वपाः इति रूपम्। प्रकृते वार्तिककारः न्यासं करोति। आतो धातोः इति सूत्रस्य स्थाने आतोनापः, आतः अनापः, अनापः आबन्त भिन्नस्थले आकारस्य लोपः। एवं न्यासः भवतु रमा आबन्तस्थलम्। अत्र लोपः वार्यते किल? आतो धातोः आतोनापः इति न्यासः कृतः। तदानीं तत्र शङ्का क्रियते। हा हा शब्दः, ततः शस् प्रत्ययः। शस् प्रत्यये हा हा अस्। अत्रापि आतोनापः यदि न्यासः तर्हि लोपः प्रसज्येत। अयं दोषः। कुत्र? न्यासपक्षे। आतोनापः इति न्यासपक्षे। हा इति शोकव्यञ्जकशब्दं जहाति। ओ हाक् त्यागे इति हा इति धातोः हा हा इति शब्दस्य निष्पत्तिः, अर्थात् अयं क्रियावाचकः शब्दः इत्युच्यते। तर्हि सान् इति प्रत्युदाहरणं बोध्यं। कथं? सान् इत्युक्तौ अकारेण सहितः साः। हा नाम विष्णुः, तेन सहितः साः।
तस्य द्वितीया बहुवचने सान्। अत्र आबन्त भिन्नत्वेन किं भवति? आकारलोपः प्रवर्तेत, अयं दोषः। अतः आतोनापः इति न्यासः न युक्तः। शेखरकृत किमुच्यते? क्त्वः आतो धातोः इति वर्तते, परन्तु क्त्वः श्नः इत्यादयः प्रयोगाः उपलभ्यन्ते। श्नश्शानध्यौ श्नः, अत्र आलोपः कृतः। क्त्वः, क्त्वा इत्यस्य षष्ठी एकवचनं क्त्वः, तर्हि धातुः न भवति, आलोपः न प्राप्नोति, अतः आतोनापः इति न्यासः कृतः। आतोनापः आबन्तभिन्नं भवति, अतः आलोपे अप्राप्ते आतः इति न्यासः कृतः। परन्तु भाष्ये आतो धातोः इति सूत्रे आतः धातोः इति योगविभागः कृतः। आतः इति योगविभागेन आतोनापः इति न्यासः भाष्यकृता प्रत्याख्यातः। अर्थात् आकारान्त धातु प्रकृतिका अतिरिक्तानाम् आकारान्त प्रातिपदिकानां यदि अभिधानं भवति तदा आतः इति योगविभागेन लोपः प्रवर्तते। आकारान्त धातु प्रकृतिकातिरिक्तानाम् आकारान्त प्रातिपदिकानाम्, आकारान्त धातु प्रकृतिका अर्थात् सा आकारान्त प्रातिपदिकम्, आकारान्त धातु प्रकृतिकं न भवति, आकारान्त प्रातिपदिकं भवति। यदि तादृशानाम् आकारान्तानाम् अभिधानं तदानीम् आतः इति योगविभागः, तेन योगविभागेन लोपः इष्यति। आरम्भ प्रत्याख्यानयोः फलैक्यं सम्पादनीयम्। आरम्भः आतोनापः वार्तिकारम्भः, वार्तिकप्रत्याख्यानम् आतः इत्यनेन। तदर्थं नाम फलैक्यसम्पादनाय आकारान्त धातु प्रकृतिकातिरिक्तानाम् आकारान्त प्रातिपदिकानाम् अनभिधानम् अवश्यम् अङ्गीकर्तव्यम्। एवञ्च सा इत्यादयः शब्दाः न सन्ति। यदि अभिधानं भवतु, क्वचित् अभिधानम्, अभिधानेपि फलैक्याय आतः इति योगविभागेन लोपः अवश्यम् अङ्गीकार्यः। नो चेत् फलभेदः भवति। कथं? सान् वार्तिककारमते आतोनापः इति न्यासे आबन्तभिन्नत्वेन लोपः प्राप्नोति। भाष्यकारमते लोपः न प्राप्नोति। एवं रीत्या फलभेदः आपद्येत। फलैक्यं सम्पादनीयं। वार्तिक आरम्भपक्षे, वार्तिक प्रत्याख्यानपक्षे फलभेदः निराकार्यः, फल ऐक्यं सम्पादनीयं। कथं सम्पादनीयं? फलैक्याय आतः इति योगविभागः अवश्यं कर्तव्यः। आकारान्त धातु प्रकृतिकातिरिक्तानाम् आकारान्तानाम् अभिधाने वार्तिकारम्भ प्रत्याख्यानयोः फलैक्यं सम्पादनीयं किल? वार्तिकारम्भपक्षे लोपः प्राप्नोति। तदर्थं किं वक्तव्यम्? आतो धातोः इति वर्तते किल, तत्र धातुपदस्य आबन्तनिवृत्तिमात्रफलकत्वं वक्तव्यम्। आबन्तनिवृत्तिमात्रफलकत्वं नाम धातोः आकारस्य लोपः इत्यर्थः न। फलैक्यसम्पादनाय धातुपदम् उपलक्षकं भवति। आबन्तस्य निवृत्तिः, आबन्तस्य निवृत्तिमात्रफलकत्वम् अर्थात् वार्तिककारमते लोपः, भाष्यकारमतेपि लोपः। फलैक्यसम्पादनाय धातुपदस्य पक्षद्वयेपि आबन्तनिवृत्तिमात्रफलकत्वं वक्तव्यम्। धातुपदस्य एवं रीत्या किमुक्तम्?
आबंत निवृत्ति फलकत्वम् उक्तम् अयमर्थः लब्धः। सान् आभिन्नत्वम् आकारलोपस्य इष्टत्वम् आकारलोपः इष्यते अतः सान् इति प्रत्युदाहरणं भवितुं नार्हति। तत्रापि आकारलोपः इष्ट एव। तर्हि किं प्रत्युदाहरणं? रमा इत्यादिकं प्रत्युदाहरणं। सूत्र वार्तिक भाष्यकाराणां मतैक्याय धातोरित्यस्य अवश्यं प्रागुक्तरीत्या आबंत निवृत्ति मात्र फलकत्वं वक्तव्यं। यदि सान् इत्यादेः अभिधानं लोपः इष्यते तदानीं रमा इत्यादिकं तस्य व्यावर्त्यं नाम आबन्तत्वेन अत्र आकारलोपस्य प्राप्तिः नास्ति। अत्र आक्षेपः क्रियते आबन्त मात्र निवृत्ति फलकत्वम् इत्युक्तं धातुपदस्य। एकम् उदाहरणं मालेव आचरति मालाति मालेव आचरति तत्करोति। आचारार्थे क्विप् प्रत्ययः मालेव आचरति आचारार्थे क्विप् प्रत्यये माला तस्य धातुत्वं ततः तिप् प्रत्यये मालाति। इदानीं माला इति आचारार्थ क्विबन्तात् कर्तरि क्विप् नाम धातोः कर्तरि क्विप्। इदानीं माला इति कर्तृ क्विबन्त माला शब्दः प्रातिपदिकं ततः शस् माला अस् तस्य धातुत्वं वर्तते। कुतः? आचारार्थ क्विबन्तः धातुः भवति धातुत्वं स्थानिवत्वेन वा तत्र अनुवर्तते अतः आतोलोपः प्राप्नोति। अतः धातुपदस्य आबंत निवृत्ति फलकत्व कथनं कथं संगच्छति? धातुपदस्य अत्र माला शब्दः निष्पन्नः ततः शस् प्रत्ययः कृतः आतः लोपप्राप्त्या धातुपदस्य आबंत निवृत्ति फलकत्व कथनं न युज्यते किल इति आक्षेपः कृतः। समाधानमुच्यते आबन्तात् आचारक्विबेव न भवति। भाष्ये आचारक्विबन्तात् कर्तृक्विपः प्रयोगः कुत्रापि न दृश्यते अतः मालेव आचरति तस्य धातुत्वं सम्पादितं ततः कर्तृक्विप् इति माला धातुत्वम् आतो धातोः आतः लोपः तत्र अतः आबन्त निवृत्ति फलकत्वं कथम् इति प्रश्नस्य इदानीम् अवकाशः नास्ति। आबन्त भिन्न अधात्ववयव आकारान्तानां लोपः अङ्गीक्रियते तत्र किं प्रमाणम् इत्युक्तौ प्रथमयोः पूर्वसवर्णः इति भाष्यम् अत्र प्रमाणम्। आबन्त भिन्न अधात्ववयव आकारान्तानां कथं बाध्य सामान्य चिंता पक्षः एकः पक्षः स्वविषये यद्यत् प्राप्नोति तत्सर्वं बाध्यमेव इति पक्षः। अस्मिन् पक्षे अतो गुणे इति पररूपम् अकस्सवर्णे दीर्घः इत्यस्यैव प्रथमयोः पूर्वसवर्णः इत्यस्यापि बाधकं भवति। एवञ्च रामशब्दात् शस् प्रत्ययः पररूपं नत्वं रामन् इति प्राप्नोति इति शङ्का कृता। ततः बहूनि समाधानानि उक्तानि। अन्ते तदनन्तरम् अथवा योगविभागः करिष्यते इति समाधानान्तरम् उक्तवान् भाष्यकारः। कथं तत्र योगविभागः? बहुवचने जल्येत् बहुवचने इति योगविभागः। बहुवचने सुपि इत्यनुवर्तते बहुवचने सुपि परे अदन्तस्य अङ्गस्य दीर्घः। इदानीं राम जस्
पररूपं बाधित्वा अनेन योग विभागेन दीर्घे रामा अस् सवर्ण दीर्घः रामाः एवं शशि दीर्घः ततः पूर्व सवर्ण दीर्घः ततः नत्वं रामान् एवं स्थिते षष्ठी बहुवचनं पश्यामः राम आम परत्वात् नित्यत्वात् ह्रस्व नद्यापो नुट् नुटं बाधित्वा योग विभागेन दीर्घः प्रवर्तते तदानीं रामा आम तर्हि ह्रस्वान्तः न भवति नुट् न प्राप्नोति किल इति आक्षेपः तस्य समाधानमुक्तम् आज्यसेरसुक् इति सूत्रात् आत् इति पदम् अनुवर्तते ह्रस्वनद्यापो नुट् इति सूत्रे एवञ्च आकारान्तादपि नुडागमः एवञ्च दोषः नास्ति रामाणाम् इदानीं कीलालपा आम् यदा पूर्वं रामाणाम् इत्यत्र नुट् सम्पादितः तुल्ययुक्त्या अत्रापि नुडापत्तिः इति आक्षेपः कृतः तस्य समाधानं किमुक्तं ह्रस्वनद्यापो नुट् इति सूत्रे आतो धातोः इति सूत्रम् अनुवर्तते ह्रस्वनद्यापो नुट् इति सूत्रस्य नुडागमः इत्यर्थः वर्तते परन्तु अस्यैव सूत्रस्य अन्योपि अर्थः आतो धातोः इत्यनुवर्तते आमि परे आतः धातोः लोपः भवति कीलालपाम् अत्र नुटं बाधित्वा अनेन आतः यदि धातुः तदानीं लोपः तद्भिन्नस्थले नुडागमः आतः लोपे इष्टसिद्धिः इति समाधानमुक्तम् ह्रस्वनद्यापः इत्यत्र आज्यसेरसुक् इति सूत्रात् आत् इत्यनुवृत्त्या इष्टसिद्धौ आग्रहणं न कार्यम् अर्थात् आग्रहणस्य तत्र आवश्यकता नास्ति इति लाघवं वर्तते इति अनुवृत्तिवादिनः अभिप्रायः धातुपदस्य अधात्ववयव आकारान्तानां साशब्दादीनां लोपाभाव स्वीकारे आग्रहण अनुवृत्त्यभाव पक्षे हाहाम् इत्यादौ हाहा ह्रस्वान्तत्वं नास्ति तर्हि नुटः प्रसंग एव नास्ति एवञ्च लोपे सवर्णदीर्घे वा वैलक्षण्यं नास्ति लोपः भवतु हाहां सवर्णदीर्घः भवतु हाहां कस्मिन् पक्षे आग्रहण अनुवृत्त्यभाव पक्षे अनुवृत्ति पक्षे हाहां इत्यादौ आकारान्तः तदानीं नुट् प्रसज्येत फलभेदः वर्तते तदानीम् आतो धातोः इत्यनुवर्त्य लोपेन नुड्वारणपरं यद् भाष्यं पूर्वं प्रतिपादितं वर्तते तत् असङ्गतं स्यात् अतः किं वक्तव्यं धातुपदस्य आबन्तनिवृत्तिमात्र फलकत्वम् अवश्यं स्वीकार्यं नो चेत् प्रागुक्त भाष्य विरोधः एवञ्च यदा आबन्तनिवृत्तिमात्र फलकत्वम् अङ्गीकृतम् एतस्य व्यावर्त्यं किं भवति रमा आबन्तभिन्नस्थले धात्ववयव अधात्ववयव आकाराणां लोपः स्यात् विश्वपः एवं क्त्वः श्नः सर्वत्र सिद्ध्यति शेषोऽघ्यसखि अन्यत् सूत्रं यू इति पदम् अनुवर्तते ङितिह्रस्वश्च इति सूत्रात् ह्रस्वः इति पदमपि अनुवर्तते तच्च ह्रस्वः इति युभ्यां प्रत्येकं सम्बध्यते शेषः इत्यपि युभ्यां प्रत्येकं सम्बध्यते शब्दस्वरूपं युभ्यां विशेष्यते तदानीम् अर्थः कथं लभ्यते अनदीसंज्ञौ ह्रस्वौ यौ यवर्णो वर्णौ तदन्तं सखिवर्ज्यं घिसंज्ञं स्यात् तदन्तविधिः शब्दस्वरूपं विशेष्यम् अध्याहृत्य अत्र सूत्रे शेषग्रहणं न स्यात् तर्हि
मतिशब्दस्य ङिति ह्रस्वश्च नदी संज्ञा वर्तते तदानीमेव घिसंज्ञापि स्यात्। मति ये नदीत्वात् आन् नद्याः आडागमः आटश्च वृद्धिः मति ऐ इदानीं घिसंज्ञापि वर्तते गुणः अयादेशः घेर्ङिति मतयै इति अनिष्टं स्यात्। शेषग्रहणाभावे यदा नदी संज्ञा तदानीं घिसंज्ञापि स्यात् अतः शेषग्रहणं। वस्तुतस्तु आकडारादेका संज्ञा तेनैव सिद्ध्यति इष्टं शेषग्रहणं स्पष्टार्थं। यू इति पदं न स्यात् तर्हि मातृ तत्रापि घिसंज्ञा प्रवर्तेत। युग्रहणानुवृत्तिः मास्तु ह्रस्वः इति अनुवर्तते किल ह्रस्वग्रहणानुवृत्त्या आकारान्तेषु दोषः नास्ति। अर्थात् इदानीं शङ्का क्रियते युग्रहणानुवृत्तिः मास्तु इति आकारान्तेषु दोषः नास्ति अदन्तस्य घिसंज्ञा भवतु तर्हि अकारस्य गुणे पुनः अकार एव घित्वेपि क्षतिः नास्ति। रामेण इणादेशेन बाधात् आङ्गोणास्त्रियां न प्रवर्तते घेर्ङिति गुणः भवति इत्युक्तौ इक् परिभाषा उपतिष्ठते रामस्य घित्वेपि न क्षतिः। अच्यघेः तत्र इदुभ्याम् इत्यनुवर्तते एवञ्च रामे सप्तमी एकवचनेपि दोषः नास्ति अतः यु इति अनुवृत्तिः मास्तु इति आशंका। समाधानमुच्यते यदि यु इति न भवति शङ्ककस्य अयम् अभिप्रायः। यदि यु इति न वर्तते मातृ ऋकारान्तस्यापि घिसंज्ञायां मातृङे गुणे मातरे इति अनिष्टं स्यात् अतः युग्रहणम् आवश्यकम्। आङ्गोनास्त्रियाम् आङ्गः नादेशः कदा अस्त्रियां लाघवात् अस्त्रियामित्यस्य स्थाने पुंसीति भवतु इति चेत् समाधानमुच्यते अमुनाकुलेन मत्वोत्वयोः असिद्धत्वेन इकोचि विभक्तौ नपुंसके नुमागमः न भवेत् पुंस्त्वाभावात् नाभावोऽपि न भवेत् तर्हि अमुना इति रूपं न सिद्ध्येत्। ने तन्त्रेण निर्देशः नाम नाभावस्य नकारस्य उभयोरपि ग्रहणं नुमि कर्तव्ये मुत्तं नासिद्धम् इति वक्तुं न शक्यते। कुतः तत्र ने इति तन्त्रेण निर्देशः इत्युच्यते। एवञ्च नमुने इति सूत्रे नमुने ने इति तन्त्रेण निर्देशः नाम नाभावस्य नकारस्य उभयोरपि ग्रहणं नाभावे कर्तव्ये नकारे कर्तव्ये असिद्धत्वं नास्ति इति वक्तुं न शक्यते। तन्त्रेण निर्देशे ज्ञानगौरवम् अतः नमु टादेशे किञ्च नमु टादेशे इति वार्तिक विरोधोऽपि भवति।